सिद्धे गतिं कृष्ण गच्छति कच्चिन्न भय विभ्रष्टः छिन्न भ्रम नश्यति अप्रतिष्ठो महाबाहो विमोढो ब्रह्मणः पथि चेत्मने संशयं कृष्ण चेत्त्वमर्हस्य शेषतः वदन्यः संशयस्यास्य चेत्थानमुपपद्यते श्रीभगवानुवाच पार्थनैवेह नामत्र विनाशस्तस्य विद्यते न हि कल्याणकृतश्चेत् गच्छति प्राप्य पुण्यकृतान् लोकान् पुषित्वा शाश्वती समाः शुचेनां श्रीमतां गेः योगाभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म ईदृशं तत्र तं बुद्धि संयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धो पूर्णन्दन पूर्वाभ्यासेन तेनैव क्रियते हव श्रोपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धः ततो याति परां गतिम् इति षष्ठो